दशकं 62 गोवर्धनबलिः। कदाचित् गोपालान् विहितमकसंभारविभवान् निरीक्ष्य त्वं शौरे मघवमदमुद्वंसितुमनाः विजानन्नप्येतान् विनयमृदुनन्दादिपशुपान् अपृच्छत् को वायं जनक भवतामुद्यम इति। भभाषे नन्दस्त्वां सुतननुविधेयो मघवतः मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवीं। नृणां वर्षायत्तं निखिलमुपजीव्यं महितले विशेषादस्माकं तृणसलिलजीव्या हि पशवः इति श्रुत्वा वाचं पितुरयि भवानाह सरसं दिगे तन्नो सत्यं मघवजनिता वृष्टिरिति यत् अदृष्टं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय ददते। इदं तावत् सत्यं यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरच बलभर्त्रे समुचितः। सुरेभ्योऽप्युत्कृष्टाः ननु धरणिदेवाः क्षितितले ततस्तेऽप्याराध्याः इति जगदित त्वं निजजनान्। भवद्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः द्विजेन्द्रानर्चन्तो बलिमददुच्चैः क्षितिभृते। व्यदुप्रादक्षिण्यं सुभृशमनमन् आदरयुताः त्वमादशैलात्मा बलिमखिलम् आभीरपुरतः। अवोचश्चैवं तान् किमिह विततं मे निगदितं गिरीन्द्रो नन्वेषः स्वबलिमुपभुङ्क्ते स्ववपुषा। अयं गोत्रो गोत्रद्विषि च कुपिते रक्षितुमलं समस्तानित्युक्ताः जहुषुरखिला गोकुलजुषः। परिप्रीतायाताः खलु भवदुपेता व्रजजुषो व्रजं यावत्तावत् निजमकविभङ्गं निशमयन्। भवन्तं जानन्यप्यधिकरससा क्रान्तहृदयः न सेहे देवेन्द्रः त्वदुपरचित आत्मोन्नतिरपि। मनुष्यत्वं यातो मधुभिदपि देवेष्वविनयं विदत्ते चेनष्टः त्रिदशसदसां कोऽपि महिमा। ततश्च ध्वंसिष्ये पशुपहतकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं स किल मघवा दुर्मदनिधिः। त्वदावासं हन्तुं प्रलयजलदानम्बरभुवि प्रहिन्वन् बिभ्राणः कुलिशमयमभ्रेभगमनः। प्रतस्तेऽन्यैः अन्तर्दहनमरुदाद्यैर्विहसितो भवन्मायानैव त्रिभुवनपते मोहयति कम्। सुरेन्द्रक्रुद्धश्चेत् द्विजकरुणया शैलकृपयापि अनातङ्कोऽस्माकं नियत इति विश्वास्य पशुपान्। अहो किन्नायातो गिरिभिदिति सञ्चिन्त्य निवसन् मरुद्गेहाधीश प्रणुदमुरवैरिन्मम गदान्। श्रीकृष्ण शरणं मम गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।